पश्यामि तेजो निबिडतर कलायावली लोभनीयं पीयूषाप्लावितोऽहं तदनु तदुदरे दिव्यकैशोरवेषं तारुण्यारम्भरम्यं परमसुखरसास्वाद रोमाञ्चिदाङ्गैः आवीतं नारदाद्यैः विलसदुपनिषत् सुन्दरी मण्डलैश्च नीलाभं कुञ्जिदाग्रं घनममलतरं संयतं चारुभङ्क्या रत्नोतं साभिरामं वलयिदमुदयच्चन्द्रकैः पिञ्चजालैः मन्दारसृङ्निवीतं तव भृतुगवरीभारमालोकयेऽहं स्निग्धश्वेदूर्ध्वपुण्ड्राम् अपि च सुललितां फालबालेन्दुवीतीं हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलदलाकारम् आमुग्धतारं कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मय्यनाते उत्तुङ्गोल्लासिनासं हरिमणिमुकुर प्रोलसत् गण्डबाली व्यालोलत् कर्णपाशाञ्चितमकरमणि कुण्डलद्वन्द्व दीप्रम् उन्मीलदन्तभङ्क्ति पुरदरुणधरच्छाय बिम्बान्धरान्तः प्रीतिप्रस्यन्तिमन्तस्मित मधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवालेनोपात्तां वेणुनाळीं प्रसृतनखमयूगाङ्गुली सङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविगसत् रागमुद्भाव्यमानैः सप्तब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीतीम् उत्सर्पत्कौस्तुभश्री तदभिररुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं तरलधरसमुद्दिप्रहारप्रदानं नानावर्णप्रसूनावलिकिसलयिनीं वन्यमालां विलोलल्लोलम्बां लम्बमानाम् उरसि तव तदा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशयविगसत् सौरभाकृष्टलोकं लीनानेकत्रिलोकी विदतिमभिकृशां बिभ्रतं मध्यवल्लीं शक्रास्मन्यस्त तब्धोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मि पुटमणिरशना किङ्किणी मण्डितं त्वाम् ऊरू चारू तवोरु गणमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्ताद् न्यसनधृतसमस्तार्थपाली समुद्गच्छायं जानुद्वयञ्च क्रमभृतुलमनोज्ञे च जङ्घे निषेवे मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत्प्रणदजनुमनो मन्दरोद्धार कूर्मम् उत्तुङ्गाताम्रराजन् नकरहिमकरज्योत्स्नया शाश्रितानां सन्तावद्वान्तहन्त्रीं दधिमनुकलये। मङ्गलाम् अङ्गुलीनां योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिबाधां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रतिशतु परमानन्द सन्दोहलक्ष्मीम्। अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथक्षमेताः स्तोत्रं च तत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात्। त्वेधा नारायणीयं श्रुतिशुश्रुतसा सुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम्। योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोहलक्ष्मीम्। अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथक्षमेताः स्तोत्रं चैस्तत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूया। त्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम्। इदमिह कुरुताम् आयुरारोग्यसौख्यम्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नारायण अखिलगुरो भगवन् नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द।